आदौ मङ्गलं वदामः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। नमः सर्वेभ्यः। नमस्ते। नमस्ते। पूर्वस्मिन् वर्गे पठितान् अंशान् भवन्तः सर्वे स्मरन्ति वा? पूर्वस्यां कक्षायां तव्यत् अनियर् एतौ प्रत्ययौ वयं पठितवन्तः। तव्यत् अनियर् नाम यथा कर्तरी प्रयोगे विधिलिंग लकार वर्तते, तस्य भावः तव्यत् अनियर् इति नाम एतौ प्रत्ययौ प्रकटयं कुरुतः। तेषां रूपाणि कथं सन्ति? यथा अत्र भवति सेवकः कार्यं कुर्यात्। कर्तरी प्रयोगे सेवकः कार्यं कुर्यात्। कर्मणि प्रयोगे कथं भवति? तव्यत् अनियर् प्रत्ययौ सेवकेन कार्यं करणीयं, सेवकेन कार्यं कर्तव्यं, तावत्। तथा रूपाणि सन्ति। तत्र कुत्रापि प्रश्नः अस्ति वा? कोऽपि क्लेशः अस्ति वा? अस्ति चेत् पृच्छन्तु। अधुना संख्या निर्दिष्टा वा? अत्र प्रिया महोदयायाः संख्या का अस्ति? अत्र स्वप्ना महोदया प्रथमा अस्ति, अनन्तरं सरस्वती महोदया द्वितीया अस्ति। तत्र परिवर्तनं करोतु महोदय। सरस्वती महोदय तत्र 02 इति लिखतु कृपया। महोदय मम अपि संख्या नास्ति। अस्तु। सरस्वती महोदय श्रूयते वा? तत्र रीनेम करोतु शक्यमस्ति चेत्। 02 आगच्छति। अस्तु। अनन्तरम् इंदिरा महोदय, जयंती महोदय, अनिल महोदय, कार्तिक महोदय, अनन्तरं प्रिया महोदय भवती 6 इति संख्या स्वीकरोतु। तत्र परिवर्तनं करोतु, रीनेम करोतु। मम संख्या 6 अस्ति। 6 अस्ति वा? 7 इति स्वीकरोतु। क्षम्यतां, 5 इति स्वीकरोतु। 5 न दृश्यते अत्र। 5 अस्ति। क्षम्यतां, अस्ति 7 इति स्वीकरोतु। क्षम्यताम्। अनन्तरं का अस्ति अत्र? लक्ष्मी महोदय भवती 8 इति स्वीकरोतु। अस्तु महोदय। अनन्तरं कृष्णा जया महोदय भवती 9 इति स्वीकरोतु। सुकन्या महोदय 10 अस्ति एव। गीता पुजारी महोदय भवती 11 इति संख्या स्वीकरोतु कृपया। महोदय मम 9 अस्ति। अस्तु, अधुना परिवर्तयामः, चिन्ता नास्ति। 11 इति स्वीकरोतु अधुना। अस्तु महोदय। अद्यतन कक्षायाः संख्या 11 इति स्वीकरोतु। लक्ष्मी महोदय। अस्तु महोदय, धन्यवादः। अधुना मधुमती महोदया अपि आगतवती। भवती 12 इति स्वीकरोतु मधुमती महोदय। धन्यवादः। अधुना एका कथा अस्ति। सरला कथा स्वीकरणीया वा किञ्चित् कथा स्वीकरणीया? गीता महोदय अपि आगतवती। गीता महोदय 11 अस्ति। कठिना कथा स्वीकरणीया वा सरला कथा स्वीकरणीया? कठिना कथा। कठिना। उत्तमम्। We have graduated. सरला कथा से। उत्तमम्। पश्यतु, अत्र अस्ति किञ्चित् स्तम्भलेखः अस्ति। स्तम्भलेखः इत्युक्ते कस्य क्रमः अस्ति? स्वप्ना महोदय भवती आरम्भं करोतु। प्रजाः क्रियाशीलाः करणीयाः। प्रजाः क्रियाशीलाः करणीयाः। केन करणीयाः वा कैः करणीयाः? दृश्यते वा कुत्रापि?
महोदय भवती वदतु। Can you make it little bigger, Mahodaya? ओके अस्तु, ऐ केन् मेक् इट् इति पर्याप्तमस्ति वा? आम् इति पर्याप्तमस्ति वा? अस्ति महोदय। प्रजाः क्रियाशीलाः करणीयाः प्रजाः क्रिया इति शीर्षकम् अस्ति। प्रजाः क्रियाशीलाः करणीयाः। क्रियाशीलाः करणीयाः पठामि वा? हाँ पठतु। कर्तव्यतनीयं कुत्र अस्ति इति वदतु केवलं। करणीयाः। अनन्तरम् अहमेकं प्रश्नं पृष्टवान्। केन करणीयाः? अस्माभिः करणीयाः, मया करणीयाः, त्वया करणीयाः? प्रजाः करणीयाः। प्रजाः क्रियाशीलाः करणीयाः। अत्र कर्ता कः अस्ति? कर्ता क्रियाशीलाः करणीयाः। People should be made active by whom? कर्ता कः अस्ति अत्र? सर्वकारः वा? नास्ति, कर्ता निर्दिष्टं नास्ति, परञ्च कर्ता कः? कर्ता का? सर्वकारः वा? राजा सर्वकारेण कारेण सर्वकारेण इति एकं शक्यमस्ति। अनन्तरं राजा करणीया राजा राजा महाराजेन राज्ञा प्रजाः क्रियाशीलाः करणीयाः। अनन्तरं केन करणीयाः? अस्माभिः नेतारः नेतारः। नेतारः तत्र किं भवति? नेतृभिः प्रजाः क्रियाशीलाः करणीयाः। तर्हि कर्ता इति निर्दिष्टं नास्ति। कर्ता अस्माभिः भवेत्, राज्ञः भवेत्, नेतृभिः भवेत्। अस्तु, पठामः। स्वप्ना महोदय प्रथमं वाक्यं पठतु। मनुष्यसमाजम् आकुलयन्ति नानाविधाः विपदः यासु सर्वप्रथमं स्थानं दारिद्र्यस्य। मनुष्यसमाजम् आकुलयन्ति नानाविधाः विपदः यासु सर्वप्रथमं स्थानं दारिद्र्यस्य। अवगच्छति वा? न आगतम्। तर्हि प्रयत्नं करोतु। मनुष्यसमाजं सर्वे मनुष्यजनाः सर्वे जनाः। अनन्तरम् आकुलयन्ति, समीकुर्वन्ति, समुक्कुर्वन्ति नाम आकुलयन्ति नाम ते तस्य ट्रबल्ड बाय ट्रबल्ड बाय इति दे फेस आकुलयन्ति। नानाविधाः विपदः इत्युक्ते किम्? आपदः नाम एक्सिडेंट इत्युक्ते एडवर्सिटी। आङ्ग्लभाषायाम् एडवर्सिटी इति वदामः खलु। विपदः अत्र बहुलिङ्गशब्दः अस्ति, स्त्रीलिङ्गशब्दः अस्ति विपदः। अत्र नानाविधाः इति लिख्यते खलु। नानाविधाः, विधाः इति बहुवचने अस्ति, विपद अपि बहुवचने अस्ति। नाना इति विशेषणम् अस्ति कस्य? विपदस्य। नानाविधाः विपदः। महोदय विपद प्रातिपदिकं का? विपद दकार विपद। आम् विपदौ विपदे विपदः इति दश रूपाणि अस्ति। स्वप्ना महोदय करोतु अग्रे। अत्र यासु सर्वप्रथमं स्थानं दारिद्र्यस्य। यासु इत्युक्ते अहं न जानामि। न जानाति वा? यासु सर्वप्रथमं स्थानम् इति तु अवगतं। दारिद्र्यस्य यासु या विपदः सन्ति तासु सर्वप्रथमं स्थानं दारिद्र्यं।
इति तस्य अर्थः। सर्वे अवगच्छन्ति वा? हा, अस्तु। महोदय यासु तासु इत्युक्ते किम्? हा, तासु सप्तमी विभक्ति बहुवचनं यासु। हा, यासु यः बालकः यः उन्नतः बालकः अस्ति सः मम पुत्रः। यः सः, तथैव यासु तासु सप्तमी बहुवचने। सरस्वती महोदय भवती नयतु अग्रे। मानव संस्कृतेः आरम्भकालतः मनुष्याः दारिद्र्यात् मोचनाय कठिनप्रयत्नान् कुर्वन्तः स्थिताः। मानव संस्कृतेः in the human संस्कृतेः civilization from the beginning, आरभ्य कालतः from the beginning period, मनुष्याः humans दारिद्र्यात्, this is पंचमी विभक्ति एकवचनं, poverty, out of from poverty, मोचनाय, the freedom from poverty, that's what it means. अत्र संस्कृतेन एव तस्य अनुवादं करोतु, नाम स्वशब्दान् योजयतु कृपया। करोतु। मोचनाय विमुक्ति, विमुक्ति उत्तमं, विमुक्ताय कठिनप्रयत्नान् कुर्वन्तः, कष्टेन प्रयत्नान् कुर्वन्तः स्थिताः आसीत्। कुर्वन्ति इति स्वीकरोतु, कुर्वन्ति। मनुष्याः कठिनप्रयत्नान् कुर्वन्ति। किमर्थं कुर्वन्ति? दारिद्र्यात् मोचनाय कठिनप्रयत्नान् कुर्वन्ति। अत्र मानव संस्कृतेः अत्र कस्यां विभक्तौ अस्ति? सप्तमी विभक्ति एकवचनं। सप्तमी अस्ति वा? संस्कृतिः स्त्रीलिङ्गशब्दः अस्ति। संस्कृतेः षष्ठी एकवचनम् अस्ति खलु। मानव संस्कृतेः आरम्भकालतः मनुष्याः दारिद्र्यात् मोचनाय कठिनप्रयत्नान् कुर्वन्तः स्थिताः। अस्तु, सर्वे अवगच्छन्ति किल? आं महोदय। अस्तु, अधुना तृतीयः कस्य क्रमः अस्ति? अहं वदामि। वदतु। इदानीमपि महान्तः प्रयासाः विधीयन्ते च। पूर्वस्मिन् वाक्ये कठिनप्रयत्नः, इदानीन्तनकाले अपि मनुष्यः दारिद्र्यात् विमोचनाय अनेकाः प्रयासाः कुर्वन्तः अस्ति। अनेके प्रयासाः वा कुर्वन्तः सन्ति अधुनापि। विधीयन्ते इत्युक्ते कुर्वन्ति, विधीयन्ते। इदानीमपि महान्तः प्रयासाः, अत्र महान्तः इति महत् शब्दः द्वितीय बहुवचनं। द्वितीय बहुवचन, यत्र प्रथमा बहुवचनम् अस्ति खलु। महान्तः, महान्तौ महान्तः, महान्तं महान्तौ महतः इति भवति खलु। अत्र महान्तः इति प्रथमा बहुवचने अस्ति। इदानीमपि महान्तः प्रयासाः विधीयन्ते। अस्तु, चतुर्थः अस्ति।
दारिद्र्यस्य उपरि विजयं प्राप्तुं तस्य विरोधे युद्धं कर्तुं या इच्छा मनुजानां सा एव तान् प्रगतिं प्रति नयति। दारिद्र्यस्य उपरि विजयं सर्वं विमुक्ति इच्छति इत्युक्ते तस्य कारणात् युद्धं कर्तुं या युद्धं कृतवन्तः या इच्छा मनुजानां सा एव तान् प्रगतिं प्रति नयति। सः किम् इच्छति तदनुसारं तान् प्रगतिं प्रति नयति इत्युक्ते प्रगतिं प्रति नयति तत् again it brings प्रोग्रेस् अस्ति प्रगतिम् इत्युक्ते प्रोग्रेस् पश्यतु अस्तु। एक भागद्वयं करोतु दारिद्र्यस्य उपरि विजयं प्राप्तुं तस्य विरोधे युद्धं कर्तुं या इच्छा किं करोति दारिद्र्यस्य उपरि विजयं प्राप्तुम् इच्छति अनन्तरं तस्य विरोधे युद्धं कर्तुम् इच्छति या इच्छा मनुजानां नाम मनुष्याणां सा एव इच्छा तान् इत्युक्ते किं पुरुषाणां वा सा एव तान् प्रगतिं प्रति नयति। मनुजान् प्रगतिं प्रति नयति। का प्रगतिं प्रति नयति? सा का देश अत्र अस्ति खलु इच्छा सा इच्छा सा इच्छा एव प्रगतिं प्रति नयति। कान् नयति? मनुजान् नयति। मनुजान् नयति। हाँ, राममूर्ति महोदय अग्रिमं वाक्यं स्वीकरोतु। आं महोदय, सा इच्छाशक्तिः तद अनुसारिणी क्रियाशक्तिश्च क्षीणा भवेत् चेत् मनुष्यः दारिद्रः एव तिष्ठेत्। अहं चिन्तयामि यदि इच्छाशक्ति च क्रियाशक्ति सम्यक् न कृतवन्तः तर्हि दारिद्र्यं विमुक्तिः न प्राप्तं न भवति। कदा न भवति? इच्छाशक्ति क्रियाशक्ति इच्छाशक्तेः क्रियाशक्तेः क्षीणं भवति। क्षीणं मलिनं। क्षीणा इत्युक्ते तस्य नाम शक्ति न्यूना भवति। शक्ति न्यूना भवति खलु? तर्हि तदा किं भवति? यदा क्षीणा भवति तर्हि किं भवति? दरिद्रः तथैव तिष्ठति। दरिद्रः न विमुक्तं न भवति। अत्र तिष्ठेत् इति कस्मिन् लकारे अस्ति राममूर्ति महोदय? तिष्ठेत् पठेत् इति पठितं खलु? विधिलिङ्ग लकारे अस्ति। प्रथम एकवचनं। प्रथमपुरुषे एकवचनम् इति भवेदपि विधिलिङ्ग अस्ति खलु? आम् सत्यं। भौतिक विज्ञानस्य विकासे जाते आधुनिके काले राष्ट्रेषु प्रतिशीर्षम् आयः वर्धते इति सत्यम्। भौतिक विज्ञानस्य विकासे जाते आधुनिके काले मीन्स अधुना नाउ ओके राष्ट्रेषु देशेषु प्रतिशीर्षम् आयः
प्रतिशीर्षम् आय इत्युक्ते नेशनल पर कैपिटा इनकम। ओके वर्धते वृद्धि इति सत्यं। ओके विज्ञान भौतिक विज्ञान वर्धते, राष्ट्रेषु प्रतिशीर्षम् आय वर्धते एव। नाम विज्ञाने प्रगतिं भवति, विज्ञाने प्रगतिं भवति, विकासः भवति। अतः आधुनिककाले राष्ट्राणां प्रतिशीर्षम् आयः वर्धते इति सत्यम्। कार्तिक महोदय भवान् स्वीकरोतु अग्रिमं। भारते अपि राष्ट्रियः प्रतिशीर्षम् आयः नेशनल पर कैपिटा इनकम वर्धते इति सत्यम् एव। भारतदेशे अपि राष्ट्रियः प्रतिशीर्षं नेशनल पर कैपिटा इनकम दीयते। आयः सर्वेषु जनेषु आयः इदमेव नेशनल पर कैपिटा इनकम उच्यते। तद् प्रगतिं भविष्यति, नाम तस्य वर्धनं भवति। तस्य आयेः वर्धनं भवति खलु? वर्धनं भविष्यति। अग्रे कस्य भविष्यति वा अस्ति? न भवति अधुना भवति, प्रचलति इदानीं नाम सिद्ध्यति, तस्य वर्धनं सिद्ध्यति। महोदय भारतदेशे इन्कम टैक्स आयकर भवन इति लिखितम् अस्ति। आयकर अथवा इन्कम आयकर भवन, आयकर इत्युक्ते इन्कम टैक्स। इन्कम कर टैक्स। अग्रे कस्य क्रमः अस्ति? अत्र मम क्रमः करोतु। एवमपि असंख्याः जनाः अत्र भारतस्य समग्र previous sentence. भारतस्य समग्रः इति न पठितं खलु? प्रिया महोदय, you are on mute. म्यूट मध्ये अस्ति। प्रिया महोदय क्षम्यतां। भारतस्य समग्रः आन्तरिकः उत्पादः ग्रॉस डोमेस्टिक प्रोडक्ट अपि वर्धते एव। भारतदेशे आन्तरिकः इत्युक्ते इंटरनल, आन्तरिक इत्युक्ते डोमेस्टिक, ग्रॉस आन्तरिकः उत्पादः समृद्धः भवति, तस्य वर्धनं भवति, समृद्धः भवति, समग्र आन्तरिक उत्पादः अपि वर्धते। यदा राष्ट्रीय प्रतिशीर्षम् आयः वर्धते तदा समग्र आन्तरिक उत्पादः तस्य वर्धनं भवति एव खलु? निश्चयेन भवति। अग्रे कस्य क्रमः अस्ति? एवमेव अहं एवम् अपि असंख्याः जनाः दारिद्र्यरेखायाः अधः स्थिताः। कस्मात् असंख्याः तादृशम् अनेकाः जनाः राष्ट्रिय आयः वर्धते, तदापि असंख्याः जनाः धनं न वर्धते, ते दारिद्र्य रेखायाः अधः एव तिष्ठन्ते। यद्यपि राष्ट्रस्य आयः वर्धते तथापि असंख्याः जनाः दारिद्र्यरेखायाः अधः
एव भवन्ति, अधः एव स्थिताः, इति तस्य अर्थः। महोदय असंख्याः इत्युक्ते काउंटलेस इज इट? असंख्याः इत्युक्ते नैकाः, नाम नैके जनाः, नाम न्यूमरस् और मेनी। हाँ, अग्रे कस्य क्रमः अस्ति? हाँ, जय महोदय इति वाक्यद्वयं पठन्तु। पठतु कस्मात्। उत्तरं कस्मात् उत्तरं तु स्पष्टं। प्रवर्धमानः आयः अल्पतर संख्याकान् धनिकान् प्रतिगच्छति, न तु निर्धनान् प्रति। कस्मात् from where? उत्तरं तु स्पष्टं, आन्सर इज क्लियर, स्पष्टं, उत्तरं तु स्पष्टमेव। प्रवर्धमानः आयः प्रवर्धमानः growing income, प्रवर्धमानः इत्युक्ते प्रवर्धमानः आयः नाम अधुना यः आयस्य वर्धनं भवति खलु, प्रवर्धमानः आयः। वर्धमानस्य आयः अल्पतरसंख्यकान् धनिकान् प्रतिगच्छति, न तु निर्धनान् प्रति। हाँ, अस्ति वा? अस्य विवरणं ददातु महोदय, स्वशब्दान् ददातु। प्रवर्धमान आयः, कस्य उत्तरं स्पष्टमस्ति इति अधुना स्पष्टं करोतु। कस्य उत्तरं स्पष्टमस्ति जय महोदय? प्रश्नः कः अस्ति? प्रश्नः कः अत्र? जय महोदय। I'm not able to say in Sanskrit actually. You're not able to say in Sanskrit. प्रयत्नं करोतु, चिन्ता नास्ति, प्रयत्नं करोतु। प्रश्नः कः अस्ति? राष्ट्रस्य धनं वर्धते, राष्ट्रस्य आयः वर्धते। यद्यपि राष्ट्रस्य आयः वर्धते, तथापि किं भवति? तथापि असंख्याः जनाः दारिद्र्यरेखायाः अधः तिष्ठन्ति इति प्रश्नः अस्ति खलु? यदा राष्ट्रस्य आयः वर्धते चेत् सर्वेषाम् आयः वर्धनं भविष्यति खलु इति सामान्यतया सर्वे नाम वयं चिन्तयामः, परञ्च तथा न भवति। यद्यपि आयः वर्धते, तथापि नैके जनाः दारिद्र्यरेखायाः अधः एव तिष्ठन्ति इति प्रश्नः। कस्मात्, किमर्थं, केन कारणेन इति भवति? तर्हि तस्य उत्तरं किम् अस्ति? आयः अल्पसंख्यान् धनिकान् प्रति गच्छति, न तु निर्धनान् प्रति। आयः धनिकान् प्रति गच्छति। The wealthy people. अल्पतर संख्यकान्, अल्पतर संख्यकान् इत्युक्ते only a few group, अल्पतर, a few group, yeah, few people, few rich people. अग्रे कस्य क्रमः अस्ति? मम अवसरः महोदय। पठतु कृपया। जीवनार्थं। जीवनार्थं
अत्यावश्यकानां खाद्यं शुद्धं जलं वासगृहं वस्त्रम् इत्येषाम् अभावः अपर्याप्तता वा दारिद्र्यम् इति निरुच्यते। दारिद्र्यस्य संज्ञा का अस्ति इति संज्ञा दत्ता अस्ति अधुना। दारिद्र्य इत्युक्ते किम्? दारिद्र्य इत्युक्ते खाद्यं नास्ति, शुद्धं जलं वा वासगृहं वा नो चेत् वस्त्राणि वा अभावः नो चेत् किञ्चिदेव अस्ति। किञ्चिदेव अस्ति। अपर्याप्तता इत्युक्ते किञ्चिदेव खलु? किञ्चिदेव अभावः वा अपर्याप्तता नाम अस्ति तेषां समीपे, परञ्च पर्याप्तः नास्ति। अत्यावश्यकानां खाद्यं नाम खाद्यं नास्ति पर्याप्तं, जलं पर्याप्तं नास्ति, वासगृहं पर्याप्तं नास्ति, वस्त्रं पर्याप्तं नास्ति। अस्ति चेत् किं वदामः? दारिद्र्यम् अस्ति इति वदामः खलु। दारिद्र्यम् इति निरुच्यते, निरुच्यते, उच्यते इति कर्मणि अस्ति, तत्र निर् इति उपसर्ग अस्ति। निरुच्यते, निरुच्यते इत्युक्ते उच्यते, निरुच्यते। उच्यते इत्युक्ते कस्मिन् प्रयोगे अस्ति सुकन्या महोदय? कर्मणि प्रयोगे अस्ति। कर्मणि प्रयोगे तत्र उच्यते, तस्मात् पूर्वम् उपसर्ग अस्ति, निर् इति उपसर्ग अस्ति, निरुच्यते। महोदय एकः प्रश्नः अस्ति। अभाव शब्दः अस्ति खलु, अभाव भवति विपरीत शब्दः वा? आम्। अभावः इत्युक्ते तस्य न्यूनता। एब्सेन्स्, तस्य अभावः। अभावः इत्युक्ते एब्सेन्स्, न्यूनता नास्ति। अभावः नास्ति एव, नास्ति, तेषां समीपे नास्ति एव। तो इदानीं निर् इति उपसर्गं योजयित्वा अर्थः कः भवति महोदय? निर् उच्यते इति कथ्यते इति तस्य आशयः। कथ्यते। अग्रे गीता महोदय भवती करोतु अग्रे। महोदय, अद्यतने लोके स्वास्थ्यरक्षणं, शिक्षा, यात्रा इत्येषां सुविधायाः अभावः अपि दारिद्र्ये अन्तर्भवति। अधुना सः किं वदति लेखकः? अद्यतनकाले केवलं खाद्यं, जलं, वासगृहं, वस्त्रम् इत्येषाम् अभावः दारिद्र्यं नास्ति, परञ्च स्वास्थ्यरक्षण, आरोग्यरक्षण, शिक्षा, यात्रा, ट्रैवल इत्येषां सुविधायाः अभावः अपि इति दारिद्र्ये अन्तर्भवति। नाम इत्येतेषां दारिद्र्ये समावेशं भवति, अन्तर्भवति। अत्र इत्येतेषां तस्य विवरणं ददातु। अत्र किमस्ति शब्दः? इति एतेषां स्वास्थ्यरक्षणं, शिक्षा, in these अत्र यणसन्धि अस्ति, इति एतेषां। अस्तु, अग्रे कस्य क्रमः अस्ति? जनाः। जनाः दरिद्राः भवन्ति चेत् तत्र बहूनि कारणानि सन्ति, यथा अज्ञानं, प्रबलैः क्रियमाणं शोषणम्, अन्धविश्वासाः, आलस्यं, दुर्व्ययः, मद्यस्य कर्तव्यानां च उपयोगः, शारीरिकाः मानसिकाः च क्लेशाः, क्रियासामर्थ्यस्य उपयोगाय
विमुखता हम्म, अवसराभावः वा दीर्घं वाक्यमस्ति करोतु विवरणम् अस्य वाक्यस्य। जनाः दरिद्राः भवन्ति चेत् तत्र बहूनि कारणानि सन्ति। कानि कारणानि सन्ति वदतु। अज्ञानं, प्रबलैः क्रियमाणं शोषणं न अवगतम्। न अवगतम्। अस्तु अग्रे गच्छतु। आम् स्पष्टीकरणम्। अन्धविश्वासाः, no confidence, अन्धविश्वासाः। अन्धविश्वासाः इत्युक्ते किम्? सेल्फ कॉन्फिडेंस न विश्वासं करोति, अंधत्वेन विश्वासं करोति। Blind faith. Okay, blindfolded विश्वासः। Superstitious. अंधविश्वासः। आलस्यम् is being lazy. दुर्व्ययः, दुर् इति उपसर्ग अस्ति, व्ययः इत्युक्ते spending on unnecessary. मद्यस्य मादकद्रव्याणां मद्यस्य मादकद्रव्याणाम् उपयोगः। मद्यपानं kind of. मादकद्रव्याणाम् इत्युक्ते drugs. मद्यस्य मादकद्रव्याणां, ये द्रव्यः मादकद्रव्याणां च उपयोगः शारीरिकाः मानसिकाः च क्लेशाः। क्लेशाः is doubt or worry. Physical, mental stress. शारीरिकाः मानसिकाः च क्लेशाः। अग्रे क्रिया सामर्थ्यस्य उपयोगाय विमुखता न अवगतं महोदय। अस्तु न अवगतं चेत् तस्य स्पष्टीकरणं दास्यामि। विमुखता अवसराभावः वा? नाम अत्र विमुखता नाम किं भवति? क्रियासामर्थ्यस्य उपयोगाय सामर्थ्यमस्ति परञ्च तस्य उपयोगं न करोति। विमुखता नाम उपयोग कर्तुं न इच्छति, तस्य उपयोगं कर्तुं न इच्छति। अनन्तरं किम् अस्ति कारणम्? अवसराभावः वा? अवसरः अभावः वा? इत्युक्ते अत्र एकः अस्ति भागः, प्रबलैः क्रियमाणं शोषणं। शोषणं भवति शोषणं कैः नाम अत्र कर्मणि प्रयोगे अस्ति। अतः प्रबलैः नाम कर्तरि प्रयोगे किं भवति? प्रबलाः शोषणं वा प्रबलाः शोषणं कुर्वन्ति। प्रबलैः क्रियमाणं शोषणम् इत्युक्ते नाम तस्य कार्यं बहूनि कार्याणि कुर्वन्ति परञ्च धनं स्वल्पमेव ददाति। नाम यदा 100 रूप्यकाणि धनं दातव्यमस्ति तर्हि ते 50 रूप्यकाणि ददाति वा 80 रूप्यकाणि ददाति। तस्य शोषणं करोति। यदा तस्य किं वदामि सैलरी महोदय शोषण इनजस्टिस खलु? शोषणम् इत्युक्ते नाम तस्य शोषणं करोति। यथा सः दरिद्रः किमपि प्राप्तुं नाम प्राप्तः भवति, नाम ते तस्य कृते नाम किमपि कार्यं करोति, धनं स्वीकरोति। नाम यदा 100 रूप्यकाणि धनं तत्र भवेत् वा भवेयुः, तत्र 100 रूप्यकाणि ते न ददाति, 80 रूप्यकाणि एव ददाति। तत्र शोषणं discrimination.
Discrimination. एक्सप्लॉइटेशन Exploitation. हाँ. शोषणम् इत्युक्ते एक्सप्लॉइटेशन Exploitation. So what is this Shoshanam Bhavasindhuscha? शोषणं प्रबलैः शोषणं कुर्वन्ति समयेन धनं न ददाति समयेन कापि यदा व्यवस्था अस्ति स तेन ददति क्षम्यतां शोषणं कुर्वन्ति तर्हि अधुना दारिद्र्यस्य के कानि कारणानि अत्र बहूनि कारणानि सन्ति महोदय प्रबलैः शब्द द्वितीयाविभक्ति बहुवचन एव आम् किमर्थं तृतीया विभक्ति अस्ति खलु कर्मणि अस्ति खलु प्रबलः प्रबलाः प्रबलेन प्रबलाभ्यां प्रबलैः प्रबलाः शोषणं कुर्वन्ति प्रबलैः शोषणं क्रियमाणं प्रबल अर्थ स्ट्रांग मैन strong man. I thought prabala means by strength. No. By strength is balat. Prabalat. धन्यवाद. अधुना तर्हि दारिद्र्यस्य नाम कानि कारणानि इति महोदय क्रियमाणम् अर्थ क्रियमाणं नाम ongoing शानच् प्रत्ययः अस्ति क्रियमाणं नाम अधुना प्रचलति क्रियमाणम् अस्तु अग्रे कस्य क्रमः अस्ति अवसरः अस्ति मधुमती महोदय अस्तु अधुना स्वप्ना महोदय भवती एव पुनः एकवारं पठतु पुरतः गन्तुम् उत्कटा इच्छाशक्तिः तदर्थः अवसरः च अस्ति चेत् सर्वान् प्रतिबन्धान् निहत्य अग्रे गन्तुं समाजः शक्नुयात् पुरतः गन्तुं in front पुरतः इत्युक्ते अग्रे गन्तुं का आवश्यकी अत्र निर्दिष्टमस्ति का आवश्यकी अस्ति उत्कटा इच्छाशक्ति उत्कटा इच्छाशक्ति प्रबला इच्छाशक्ति अनन्तरं तस्य कृते किं तदर्थः अवसरः च अस्ति चेत् सर्वान् प्रतिबन्धान् इत्युक्ते दरिद्रान् निहत्य इत्युक्ते विमुच्य नाम दारिद्र्यात् विमुक्ति भवति निहत्य विमुच्य निहत्य अग्रे गन्तुं समाजः शक्नुयात् समाजः अग्रे गन्तुं शक्नुयात् कदा शक्नुयात् यदा प्रबला इच्छाशक्ति भवति यदा अवसरः च दरिद्रान् नाम दास्यन्ति तदा सर्वान् दरिद्रान् विमुच्य निहत्य समाजः अग्रे गन्तुं शक्नुयात् अत्र पुनः विधिलिङ्ग अस्ति शक्नुयात् अवगच्छति वा स्वप्ना महोदय अवगच्छति अत्र नूतनः शब्दः अस्ति उत्कटा विशेषणम् अस्ति कस्य विशेषणम् अस्ति इच्छाशक्ति अस्तु वदतु उत्कटा इत्युक्ते प्रबला तीव्रा इच्छाशक्ति सरस्वती महोदय भवती पठतु अग्रे इतः परं पठतु विदेशशासनात् स्वातन्त्र्य प्राप्तेः परं
पञ्चसप्ततितमे वर्षे भारतं प्रविशति शीघ्रम् विदेश भारतदेशं नास्ति परदेशं विदेश शासनात् शासनात् means rules Independence after विदेश शासनात् नाम ये विदेशजनाः सन्ति तेषां शासनम् आसीत् खलु rule so पंचमी विभक्ति तस्मात् शासनात् विशेष शासन आङ्ग्लेयस्य स्वातन्त्र्यं प्राप्तेः परं पञ्चसप्ततितमे 75 वर्षे भारतदेशं प्रविशति शीघ्रं शीघ्रं भारतदेशं कः कुत्र प्रविशति शीघ्रं 75तमे वर्षे प्रविशति 75तमे वर्षे प्रविशति अत्र स्वातन्त्र्य प्राप्तेः परम् अत्र कस्याः अस्ति प्राप्तेः same thing there प्राप्तेः प्राप्तिः इति शब्दः अस्ति प्राप्तिः after षष्टि और षष्टि अत्र परम् अस्ति परं तस्मात् परं स्वातन्त्र्य आफ्टर गेटिंग इंडिपेंडेंस स्वातन्त्र्य प्राप्नोति परम् अत्र पंचमी विभक्ति अस्ति प्राप्तेः पञ्चसप्ततितमे वर्षे तमे इत्युक्ते इतर तम इत्युक्ते किम् पूर्णप्रत्यय प्रथम पठितवन्तः खलु प्रथम तृतीयः विंशतेः परं किं भवति विंशतितमः अतः विंशतितमे विंशतितमे नास्ति क्षम्यताम् अत्र पञ्चसप्ततितमे इति अस्ति अग्रे तृतीयः अस्ति वदतु एतस्मिन् काले अपि जनसंख्यायाः कश्चन बृहत् विभागः दारिद्र्यात् मुक्तिं न प्राप्तवान् इति खेदस्य विषयः स्वातन्त्र्यप्राप्तेः 75 वर्षः अभवत् इदानीम् अपि जनसंख्यायाः अधिकतर भागः दारिद्र्यतः मुक्तिं न प्राप्तवन्तः एतत् दुःखस्य विषयः एषः दुःखस्य विषयः उत्तमम् जनसंख्यायाः कश्चन बृहत् विभागः नाम अधिकतरः केचन जनाः दारिद्र्यात् मुक्तिं प्राप्नुवन्तः परञ्च बहवः जनाः यावत्पर्यन्तं दारिद्र्यरेखायाः अधः एव तिष्ठन्ति एतस्मिन् काले कश्चन बृहत् विभागः दारिद्र्यात् मुक्तिं न प्राप्तवान् इति खेदस्य विषयः चतुर्थः कः अस्ति जयामः स्वातन्त्र्यानन्तर भारते सर्वकारः स्वयं सन्निधानि संकटनानि च दारिद्र्य निर्मार्जनाय जागरूकाणि आसन् स्वातन्त्र्यं परं भारते सर्वाधिकारी
स्वयं सन्निधानि इत्युक्ते स्वयकुटुम्बं सन्निधानि इत्युक्ते वंशं स्वयं सन्नद्धानि संघटनानि च दारिद्र्य निर्मार्जनाय जागरूकाणि आसन् इत्युक्ते सः सर्वाधिकाराः जानन्ति निर्मार्जनाय कारणात् जागरूकाणि इत्युक्ते विजिलेंट जागरूकाणि आसीत् जागरूकाणि आसन् द्वितीय बहुवचनं सर्वकारः सः जागरूकाणि आसन् इत्युक्ते बहुविध मनुष्याः they would have come out of poverty line. It doesn't make sense, this sentence. ते जागरूकाः आसन् परञ्च तेषां प्रयत्नाः अपर्याप्ताः. ते जागरूकाः आसन् परञ्च नाम तस्य प्रभावः न्यूनः. प्रभावः नाम लक्ष्यप्राप्तेः योग्यं नास्ति, नाम किञ्चित् कुत्रचित् अभावः अस्ति. स्वयं सन्निधानि संकटनानि स्वयं सन्निधानि इत्युक्ते मम आशयः अस्ति स्कीम्स् वा यत् किमपि प्रयत्नाः. अस्तु संघटनानि इत्युक्ते नाम प्रॉब्लम्स सर्वकारेषु सम्बद्धः सम्बद्धः नास्ति, नाम NGO वा यत् किमपि संघटनानि सन्ति खलु. संघटनानि दारिद्र्य निर्मार्जनाय जागरूकाणि आसन्. पठतु अग्रे. तत् महोदय एकः प्रश्नः अस्ति. निर्मार्जनाय इत्युक्ते निर्मार्जनाय मार्जनाय सेविका मार्जयति स्वच्छीकरोति, ते तस्य अपाकरोति नाम निर्मार्जनाय निर्मार्जति निर्मार्जनाय चतुर्थी विभक्ति उपसर्ग अस्ति मार्जनाय. बट किमर्थं निर्मार्जनाय वचनं उपयुज्यं? किमर्थं जागरूकाणि भवन्ति निर्मार्जनाय? बालकः किमर्थं पाठशालां गच्छति? पठनाय गच्छति. बालकः किमर्थं भोजनालयं गच्छति? भोजनार्थं वा भोजनाय गच्छति. निर्मार्जनाय गच्छति. निर्मार्जनाय जागरूकाणि भवन्ति वा आसन्. अवगच्छति वा अधुना? भवान् संस्कृतं पठनाय कक्षाम् आगच्छति. पठनाय अवगच्छति वा? तथैव निर्मार्जनाय. निर्मार्जनीय will be aniyar. निर्मार्जनीयम् निर्मार्जितव्यम्. अस्माभिः दारिद्र्यं निर्मार्जितव्यम्. नाम अस्माभिः सर्वेषां दायित्वम् अस्ति, अस्माकं सर्वेषां दायित्वम् अस्ति इति तस्य अर्थः. अग्रे क्रमः अग्रे. महोदय, this sentence means सर्वाकारः स्वयं सन्निधानि संघटनानि ते सर्वे दारिद्र्यं नष्टं कर्तुं जागरूकाणि आसन्. के जागरूकाणि आसन्? स्वयं सन्निधानि घटनानि च जागरूकाणि आसन्. Even सर्वकारः सर्वकारः च
स्वयं सर्वकार स्वयं संघटन त्रयः तत्र त्रयः अस्ति कर्ता त्रयमस्ति अग्रे तत् परिणामतः अस्मिन् रङ्गे महती प्रगतिः अभूत्। तत्परिणामतः कस्मात् परिणामात् तस्मात् कारणात् ते अस्मिन् जागरूकाणि आसन् खलु ते जागरूकाणि कारणात् किम् अभवत् अस्मिन् रङ्गे महती प्रगतिः अभूत्। अस्मिन् विषये महती प्रगतिः अभूत्। कस्मिन् विषये दारिद्र्यविषये महती दारिद्र्यनिर्मार्जनाय विषये निर्मार्जन महती प्रगतिः अभूत्। अभवत् इति स्वीकरोतु अधुना अभूत्। अग्रे कस्य क्रमः अस्ति भवान् अस्तु राममूर्ति महोदय भवान् एव पठतु। एवमपि दारिद्र्यम् एका समस्या अवशिष्यते एका समस्या अवशिष्यते नाम तिष्ठति शिष्यते अवशिष्टाः नाम सा समस्या अवशिष्टा अधुना समस्या प्रचलति अधुना समस्या तत्रैव अस्ति समस्या अस्ति अस्माकं पुरतः समस्या अधुना अपि अस्ति 75तमे वर्षे अपि अस्माकं पुरतः सा समस्या अस्ति एव। कोऽपि प्रश्नः अस्ति वा अत्र? आं महोदय गतानां वाक्यानां द्वयम् एव कर्ता राइट सर्वकारः च स्वयं संघटनानि सर्वकाराः नाम 25 वर्षे ये सर्वकाराः सन्ति ते सर्वे अनन्तरं स्वयं सन्निधानि नाम NGOs will say NGOs तथा वक्तुं शक्यते self-help groups संघटनानि नाम अत्र सर्वकाराः स्वयं सन्निधानि संघटनानि च जागरूकाणि आसन् इति आशयः अस्ति। अत्र कर्ता त्रयम् अस्ति सर्वकाराः अपि कर्ता कर्तृपदं स्वयं सन्निधानि अपि कर्तृपदं संघटनानि अपि कर्तृपदम्। I think स्वयं सन्निधानि संघटनानि is one word. सर्वकाराः yes स्वयं सन्निधानि सन्निधानि संघटनानि is one word. That is what I said NGO. I mean like working some group. It makes sense. It makes sense. Yes. स्वयं सन्निधानि संघटनानि इति एकः शब्दः वक्तुमर्हति। उत्तमम्। अत्र सर्वकाराः स्वयं सन्निधानि संघटनानि जागरूकाणि आसन्। उत्तमम्। Mahodaya, can you just say that in English? I've not got the essence of that sentence. After achieving independence, all the governments and the private organizations were active or were focused on poverty reduction. Yes. Or poverty elimination, so to say. कस्य क्रमः अस्ति? कार्तिक महोदय अस्ति वा? No, Mahoday, this rang is color, right? Varna is color. Varna is color. Varna. Rakta varna, Shweta varna, Here, what is the context of color? I didn't understand. It is not color. It's not color. It's a field. It's field. In this or field. विषय अस्मिन् रंगे अस्मिन् विषये दारिद्र्य निर्मार्जनाय विषये इति तस्य आशयः अर्थः। Oh, Ranga is Varna also and Vishaya also. अत्र विषयः इति तस्य Range in this field or on this stage? In this field.
Yeah, here I understood. in this subject. This is the same word which means color also, right? No, it's in regional language, Mohoday. I mean, like Kannada, Telugu. मराठी भाषायां रङ्गम् इति वदामि, रङ्ग, इत्युक्ते कलर् इत्युक्ते हिन्दी वर्णः। भाषा। परञ्च संस्कृतभाषायां तु वर्णः इति शब्दः, इति। रक्तवर्णः, पीतवर्णः। हिंदी भाषायाम् एव रंग इति रंग। Oh, in Sanskrit, ranga doesn't mean color. वर्णः इत्युक्ते कलर्। No. अग्रे कस्य क्रमः अस्ति? कार्तिक महोदय वा? No. अनिल महोदय। अनिल महोदय भवान् पठतु अधुना। इतः परम इतः अग्रे पठतु। सर्वकारेभ्यः। सर्वकारेभ्यः स्वयं सेवी संगठनेभ्यः च साहाय्यं प्राप्य अपि दारिद्र्य निर्मार्जनं न विजयपथे अस्ति इति चिन्तनीयः विषयः। सर्वकारेभ्यः इति चिन्तनीयः विषयः। सर्वकारेभ्यः च साहाय्यं चतुर्थी सर्वकारः चतुर्थी स्वयं सेवी संगठनाः चतुर्थी ओके च साहाय्यं प्राप्य ओके प्राप्य अपि दारिद्र्य निर्मार्जनं न विजयपथे अस्ति। ओके ओके सर्वकाराः स्वयं सेवी संगठनाः च सहायता करोति परन्तु दारिद्र्य निर्मार्जनं न प्राप्यते। न प्राप्यते इति चिन्तनं विषयः। इति चिन्तनीयः विषयः नाम तस्य विषयस्य चिन्तनं भवेत्। किमर्थम्? एतानि सर्वाणि संघटनानि कार्याणि कुर्वन्ति, परञ्च सर्वकाराः अपि कार्याणि कुर्वन्ति, परञ्च दारिद्र्य निर्मार्जनं न भवति, लक्ष्यसिद्धिं न भवति। किमर्थं न भवति? इति चिन्तनीयः विषयः। अग्रे कस्य क्रमः अस्ति? इदानीमेव क्षम्यताम्, इदानीमेव आपणे मध्ये दृश्यते रङ्गः इति पदस्य अर्थः वर्णः अपि अस्ति। वर्णः अपि अस्ति वा? अपि अस्ति आपटे मध्ये अस्ति। परन्तु अत्र अर्थः भिन्नः एव, परन्तु वर्णः अपि अस्ति। आपटे मध्ये अपरः अर्थः कः अस्ति तत्र? पठतु सुकन्या महोदय। स्टेज थिएटर अनन्तरं प्लेस ऑफ स्टेज थिएटर अनन्तरं अ प्लेस ऑफ असेंबली फील्ड ऑफ बैटल डांसिंग mirth nasal modification of a vowel तादृशम् अस्ति। अरीना अपि अस्ति। अस्तु, बहवः अर्थाः। थिएटर एंड बहु कॉमन यूसेज थिएटर भविष्यति इति मन्ये। नाट्यरङ्ग। अस्तु। एक अन्य एकनिमिषं वदतु। सर्वकारेभ्यः इति पंचमी विभक्ति प्रयोगः भविष्यति इति मन्ये। सर्वकारेभ्यः संस्थानेभ्यः इति पंचमी अस्ति, क्षम्यतां। सर्वकारेभ्यः स्वयं संघटनेभ्यः तेभ्यः साहाय्यं प्राप्य तेभ्यः, तत्र पंचमी अस्ति, क्षम्यतां, चतुर्थी नास्ति। अस्तु, अग्रे पठतु। पठिष्यामि। अनर्हाः बहवः एतादृशं साहाय्यं स्वकरगतं कृत्वा उपभुञ्जते। बहवः ये अर्हन्ति ते न लभन्ते सत्यम् अस्ति। अस्तु,
अनर्हाः बहवः एतादृशं सहायं स्वकरगतं कृत्वा उपभुञ्जते। बहवः स्वयंसेव संघटनं सर्वकाराः स्वसहायं कृतवन्ति। न तथा आशय नास्ति। तथा अनर्हाः नाम ये दरिद्राः, ये दरिद्राः न सन्ति, अनर्हाः अर्हता एलिजिबिलिटी, Incapable. अर्हता इत्युक्ते एलिजिबिलिटी। एलिजिबिलिटी ये नाम दरिद्राः न सन्ति, अनर्हाः, they were not eligible to take that assistance. ये बहवः अनर्हाः सहायं कृतवन्तः, परन्तु ये अर्हन्ति तेषां न सहायतां न कृतवन्तः। ते न लभन्ते ते न किमर्थं न लभन्ते? अनर्हाः बहवः स्वीकृतं, साहाय्यं स्वीकृतम्, उपभुञ्जते। उपभुञ्जते इत्युक्ते कृत्वा उपभुञ्जते, तस्य उपभोजनं करोति। भुञ्जते इत्युक्ते खादते वस्तु। Consumed. They consumed. नहीं, used it, उपभुञ्जते। अतः ये अर्हाः सन्ति तेषां कृते साहाय्यं न लभ्यते। ये दारिद्र्य महोदय स्वकरगतं कृत्वा इत्युक्ते हैंड, स्वकरगतं कृत्वा, स्वकरगतं कृत्वा उपभुञ्जते। स्वकरगतं कृत्वा उपभुञ्जते। करप्शन, तेषां प्रति ते साहाय्यम् आकृष्टं कृतवन्तः। अत्र विषयः भविष्यति इति मन्ये। किं के विषयाः? ये जनाः दारिद्र्यं नास्ति, दारिद्र्येण नास्ति, तेषु उपभुञ्जते। अन्य सर्वकार स्वयंसेव संघटनाः च स्वकरगतम् उपभुञ्जते। तदर्थं ये जनाः अर्हन्ति ते न लभन्ते। वस्तु ये जनाः दरिद्राः ते साहाय्यं न लभन्ते, इति तथ्यम् अस्ति। Two reasons for not being able to for them to not for people below poverty line not to get it. One, those who are not eligible took it, and then corruption. That's what it means. अत्र करप्शन उत्कोचस्य सन्दर्भः नास्ति। तत्र ते किं लेखः किं लिखति तत्र, ये साहाय्यार्थम् अर्हाः ते न प्राप्नुवन्ति, अनर्हाः ते साहाय्यं विषादेन प्राप्नुवन्ति। स्वकरम् उपभुञ्जते तदपि लिखितवन्तः। स्वकरं गत्वा, स्वकरं कृत्वा, स्वकरम् अपि कृतवन्तः। स्वकरगतं कृत्वा, स्वकरगतम् इत्युक्ते by some foul means they have taken that benefit. they have taken it and स्वकरगतं कृत्वा उपभुञ्जते इति तस्य। Who is doing Swakaragatam Kritva? Is it the NGO or is it the Daridram? I didn't understand. के तथा कुर्वन्ति नाम ये सन्ति खलु, जनाः एव कुर्वन्ति। नाम जनाः संघटनान् प्रति गच्छन्ति, ते वदन्ति अहमपि दरिद्रः, नाम अहमपि दरिद्रः, कृपया साहाय्यं करोतु। वस्तुतः स दरिद्रः नास्ति, यद्यपि दरिद्रः नास्ति तथापि साहाय्यं स्वीकरोति इति तस्य आशयः। अग्रे कस्य क्रमः अस्ति? महोदय, इति तथ्यम् अस्ति अर्थ इति सत्यम् अस्ति। इति तथ्यम् अस्ति, इति तथ्यम् अस्ति, नाम तस्मिन् वाक्ये तथ्यम् अस्ति, तत् वाक्यं सत्यम् अस्ति, वास्तविकता अस्ति। वास्तविकता अस्ति, नाम ते
निश्चयेन न वक्तुं शक्नोति, तत्र किञ्चित् आशयः अस्ति, ते इति तथ्यमस्ति इति। So this is one of the reasons is what they are saying, इति तथ्यमस्ति। अस्तु, अग्रे कस्य क्रमः अस्ति? मम क्रमः। वदतु। विवेचनं विना अनर्हेभ्यः दीयमानं साहाय्यं मनुष्यस्य प्रगत्यर्थम् उत्थानशक्तिं नाशयति। विवेचनं विना सम्यक् चिन्तनीयं विना, I don't know the word for discriminate, विवेकस्य विना, सम्यक् अवलोकनं विना, सम्यक् अवलोकनं विना अनर्हेभ्यः तत्र चतुर्थी विभक्ति अहं चिन्तयामि। विवेचन विना अनर्हेभ्यः दारिद्र्य अनर्हेभ्यः जनाः दीयमानं साहाय्यं मनुष्यस्य प्रगत्यर्थम् उत्थानशक्ति। विवेचनं विना अनर्हेभ्यः दीयमानं साहाय्यं मनुष्यस्य प्रगत्यर्थं किमर्थं मनुष्यस्य प्रगत्यर्थम् उत्थानशक्तिम् अहं न जानामि। उत्थानशक्तिं या शक्ति या दारिद्र्यस्य विमोचनं करोति, अपलिफ्ट इति, आङ्ग्लभाषायाम् अपलिफ्ट इति वक्तुं शक्यते। So I think I understand little in English. दारिद्र्यस्य अर्हता सम्यक् विवेचनं करणीयं, ते न कृतवन्तः, अतः किं भवति? अतः प्रगति न भवति। अतः अनर्हेभ्यः दीयमानं साहाय्यं मनुष्यस्य प्रगत्यर्थम् उत्थानशक्तिं नाशयति। I think it happens in two ways. Anharaha, they sulabhena, they use all those opportunities. I mean, like they have it easily. Tadartham they don't want to hard work. I mean, like they don't want to do any creative things. They just they have it. I mean, like they easily have it, right? They use it. And arha janaha tu they think I mean, like kitna sorry, if they want to have it, if they try a lot, still they don't get it, and that is also pragati pathe badha bhavati. नाम साहाय्यं शक्ति वा साहाय्यं उपयोजनानि सीमितानि सन्ति खलु, सीमितानि, दे आर लिमिटेड, सीमितानि सन्ति। तेषु यदा ये अनर्हाः सन्ति तेभ्यः यदा साहाय्यं दातव्यं चेत् किं भवति? अस्माकं प्रगति उत्थानशक्तिं नाशयति लेखकः वदति। अग्रे कस्य क्रमः अस्ति? नित्यं मम अवसरः महोदय। वदतु महोदय। दीयमानम् शानच् प्रत्ययः। शानच् प्रत्ययः, दीयमानं, दीयते, दीयमानं। नित्यं दारिद्राः इति मनोभावं स्वीकृत्य स्वोद्यं विना सर्वकारादिभिः दीयमानम् आर्थिकं द्रव्यात्मकं वा साहाय्यं वशे कृत्वा सदा तथैव जीवनीयम् इति चिन्ता दरिद्रजनविभागे सृज्यते इति मानवप्रेमिणः शोचनीयः विषयः। पठतु, उत्तमं वाक्यमस्ति। नित्यं दरिद्रः इति मनोभावं स्वीकृत्य स्व उदयं विना नित्यं दारिद्र्यजनाः चिन्तयति सदा अहं दरिद्रं
सदा अहं दरिद्रः एव दरिद्रमनोभावः भवति अतः ते उत्था किं वदन् स्वस्य उदयं उद्यम इत्युक्ते कर्म कार्यं स्वस्य उद्यम न भवति सर्वकारादिभिः दीयमानम् आर्थिकं द्रव्यात्मकं वा साहाय्यं वशे कृत्वा सदा तथैव जीवनीयं सर्वकारः आर्थिकसहायं वशे आर्थिकसाहाय्यं वशे कृत्वा सदा तथैव जीवनीयम् इति चिन्ता कीदृशं सर्वकारः आर्थिक सहायं कीदृशं प्राप्तुम् इति चिन्ता भवति करेक्ट् महोदय न इति चिन्ता न भवति पठतु अत्र नित्यं दरिद्रः इति मनोभावं स्वीकृत्य स्व उद्यम विना सर्वकार आदिभिः दीयमानम् आर्थिकं द्रव्यात्मकं वा साहाय्यं वशे कृत्वा नाम स्वीकृत्य सदा तथैव जीवनीयम् इति चिन्ता दरिद्र जनविभागे सृज्यते इत्युक्ते क्रियेट् नाम उत्पन्नं सृज्यते इति तादृशं दारिद्र्यजीवनम् एव इति ते चिन्तयति इति मानवप्रेमिणः शोचनीयः विषयः इति मनोभावं एतत् मनोभावं मानवप्रेमिणां शोचनीयः विषयः शोचनीय इत्युक्ते कः महोदय शोचनीयः इत्युक्ते किम् क्लेशपूर्वकः नाम खेदजनकः विषयः दुःखमय विषयः अधुना लक्ष्मी महोदय भवती अस्य वाक्यस्य विवरणं करोतु स्वशब्दान् उपयुज्य वाक्यस्य विवरणं करोतु whatever you have understood you speak in Sanskrit that big sentence दरिद्रजनाः सदा किञ्चित् साहाय्यं करोमि पश्यतु दरिद्रजनाः सर्वदा सर्वकारः दातुं साहाय्यं प्राप्त्वा एव ते जीवनं कुर्वन्ति आशयः कः अस्ति ते किं कुर्वन्ति दरिद्रजनाः ते चिन्तयन्ति सर्वकारस्य साहाय्यं अस्माकं हक्क इति वदामः सर्वदा अस्ति नाम सर्वकारस्य साहाय्यं स्वीकृत्य एव जीवनीयम् दरिद्रजनाः चिन्तयन्ति वस्तुतः स्थितिः का अस्ति तत् साहाय्यं स्वीकृत्य स्वकार्यं कृत्वा किञ्चित् धनार्जनं कृत्वा नाम दरिद्ररेखायाः उपरि गन्तव्यमस्ति खलु परञ्च ते किं चिन्तयन्ति एतत् साहाय्यम् एव अस्माकम् उपलब्धिः अस्ति इति चिन्तयित्वा ते जीवनं यापयन्ति अवगच्छति वा महोदय सर्वे अवगच्छन्ति खलु स्वप्ना महोदय इंग्लिश आङ्ग्लभाषायां तु सर्वे जानन्ति परञ्च किञ्चित् संस्कृतेन अपि अधुना न अहं न स्मरामि I just wanted a clarification in English. अस्तु So, does the sentence say that the poor think that
they will always be poor. The poor thing, they will always be poor. So they have that mentality. And also they have a mentality where they think that the help given by the government or by a private NGO is their right. And that is all that they need. And they will live within those means itself without making a self effort to go above the poverty line, is what he's saying. अवगच्छति वा अधुना? धन्यवादः. एतत् सर्वं संस्कृतेन अवगच्छतु कृपया. अस्तु, अग्रिमः कस्य क्रमः अस्ति? नित्यं दरिद्र इति शोचनीयः विषयः इति शोचनीयः. Mahodaya, is it that they have got the mentality that they are always poor, or they think that they want to be always poor so that they always keep on getting? पश्यतु, अत्र लिखितमस्ति नित्यं दरिद्राः इति मनोभावम्. नित्यं दरिद्राः इत्युक्ते I will always be दरिद्रः. So he want to be always like that, or he thinks? No, he he's like thinking that? like that. That is his thinking. That is his temperament. That is how he's thinking. Because he's not getting anything to eat, or he is not getting whatever is being fed to him, he's taking it as his right. He's not trying to go above the poverty line by making a self-effort. He's thinking that I will always be daridra. That is what he's saying. आलस्यमपि अस्ति. आलस्यमपि अस्ति. आलस्यमपि अस्ति. ते स्व उद्योगं न कुर्वन्ति. उद्यमम् अत्र लिखितमस्ति खलु. स्वोद्यमम्. उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः इति अस्ति वा उक्तिः? निःशुल्क द्रव्यं प्राप्तं आलस्यं जाता. आलस्यस्य वर्धनं भवति खलु. इदमेव कारणं तद् कार्याणि बहूनि रीजन्स् दत्तवन्तः किल उपरि दत्तवन्तः. एते कानि कारणानि कानि? एकनिमिषम्. मूलकारणम् इदमेव. पश्यतु, अत्र कारणानि दत्तानि सन्ति. सर्वेषु अज्ञानं, शोषणम्, अन्धविश्वासः, आलस्यं, दुर्व्ययः, मद्यस्य मादक उपयोगः, क्लेशः इति सर्वाणि कार्याणि. सर्वाणि कारणानि मूलम् अत्र भविष्यति. तच्चिन्तनं भविष्यति. अस्मिन् मनोभावे भवन्ति. उत्तमम्. अस्मात् मनोभावात् एव सर्वाणि कार्याणि उत्पन्नानि भवन्ति. इदम् आशयः इति मन्ये. अग्रे कस्य अस्ति अधुना? जया महोदय. समाजे अत्यन्तम् अवशाः शोचावस्थायां ये जनाः सन्ति तेषां कृते एव सर्वकारणीयं कार्यम् आर्थिकं साहाय्यं वितरणीयम् इति व्यवस्था अवश्यं करणीया भवति. समाजे in the society, समाजे सप्तमी विभक्ति. अत्यन्तम् अति प्लस अन्तम् अत्यन्तम् अवशाः शोच्यावस्थायां शोची अवस्थायाम् इति अस्ति. अवस्थायां ये जनाः सन्ति तेषां कृते किं करणीयम्? एव सर्वकारीयं all those people आर्थिकं साहाय्यं financial help वितरणीयम् iti. Is it like giving out vitraniyam? वितरणीयम् इति व्यवस्था अवश्यं करणीया भवति. इति व्यवस्था करणीया भवति. अवश्यं
is necessary. अत्यन्तम् अवशाः शोच्यावस्थायां ये जनाः सन्ति तेषां कृते किं करणीयं भवति? आर्थिकं साहाय्यं वितरणीयम्। वितरणीयं व्यवस्था इति व्यवस्था, that kind of system is very much necessary. हाँ, व्यवस्था करणीया भवति। व्यवस्था करणीया। अनियर् प्रत्यय। हाँ, अनियर् प्रत्यय अस्ति अत्रापि वितरणीयं साहाय्यं वितरणीयम्, आर्थिकं साहाय्यं वितरणीयम्। अग्रे कस्य क्रमः अस्ति? एवं चेदेव नागरिकाः आत्मनिर्भरताकाङ्क्षिणः भविष्यन्ति। नागरिकाः एवं चेदेव नागरिकाः आत्मनिर्भरताकाङ्क्षिणः इत्युक्ते आत्मनिर्भर सेल्फ डिपेंडेंट काङ्क्षिणः इत्युक्ते आत्मनिर्भरता काङ्क्षिणः नाम आत्मनिर्भरता लक्ष्य सम्यक् कर्तुं नाम want to become काङ्क्षिणः aim to become or ambition. ambitious. काङ्क्षिणः इत्युक्ते कामयति, इच्छति, डिजायर। अपरे एक शब्द अस्ति अभिलषति। अग्रे एवं चेदेव अस्य विवरणं ददातु सुकन्या महोदय। एवं चेदेव एवमस्ति तदैव नागरिकाः एतादृशं भविष्यन्ति। आत्मविश्वासी आत्मनिर्भरता काङ्क्षिणः भविष्यन्ति। कदा भविष्यन्ति? यदा ते आर्थिकं साहाय्यं वितरणीयं प्राप्स्यन्ति तदा आत्मनिर्भरता काङ्क्षिणः भविष्यन्ति। महोदय, what is this? अवशाः शोच्यावस्थायां कीदृशाः जनाः? अवशाः जनाः। कुत्र अस्ति अवशाः जनाः? शोचव्यवस्थायां सन्ति। अवशाः जनाः शोचव्यवस्थायां सन्ति। अवशाः अर्थः किम्? अवशः इत्युक्ते हेल्प्लेस् जनाः, हेल्प्लेस् वक्तुं शक्यते। अवशाः जनाः नाम किमपि न शक्यते, किमपि प्रतिरोधं कर्तुं न शक्नुवन्ति, यथा प्राप्यते तत् स्वीकुर्वन्ति इति तस्य आशयः। अवशाः। महोदय, वितरणम् इत्युक्ते किं? दानं वा? दानम् अपि अस्ति, वितरणम् इत्युक्ते सर्वत्र चैरिटी वितरणम् अस्ति। डिस्ट्रिब्यूशन विसारणं करोति, विसारयति। कस्य क्रमः अस्ति अग्रे? सर्वकारेण नागरिकाः प्रमुखप्रेक्षिणः न करणीयाः। परमुखप्रेक्षिणः न करणीयाः। सर्वकारेण नागरिकाः परमुखप्रेक्षिणः न करणीयाः। परमुखप्रेक्षिणः न करणीयाः। परमुखप्रेक्षिणः, आत्ममुखप्रेक्षिणः, परमुखप्रेक्षिणः। प्रेक्षिणः इत्युक्ते प्रेक्ष इत्युक्ते दृश्यते, पश्यति। Sorry? Audience. नाम अत्र तस्य अर्थः अस्ति आत्मनिर्भरः अस्ति, अपर तस्य विपरीत शब्दः अस्ति परमुखप्रेक्षिणः। आत्ममुखप्रेक्षिणः, परमुखप्रेक्षिणः। Who is dependent on others.
Paramukha. Not to depend on others. Atmanirbhara should, I mean, like. विलोमपदं वा आत्मनेपदी धातु अस्ति ईक्ष ईक्षते प्रेक्षते प्रेक्षते पश्यति आत्मनेपदी धातु अस्ति खलु प्रेक्षिणः प्रेक्षिणः परमुख प्रेक्षिणः so they are looking out to others for help always paramukh prekshinah आत्मनिर्भर आत्ममुख प्रेक्षिणः भवेत् न तु परमुख प्रेक्षिणः सर्वकारेण किं न करणीया वा कः न करणीया आत्मनिर्भरता भविष्यति अत्र किं दत्तमस्ति अत्र किं दत्तमस्ति सर्वकारेण नागरिकाः परमुख प्रेक्षिणः should not look at न करणीयाः अवगच्छति वा वदतु it's like saying we should depend on us and not look out for support संस्कृतेन करोतु प्रयत्नं संस्कृत सर्वकारेण नागरिकाः परमुख प्रेक्षिणः न करणीयाः वदतु संस्कृतेन वदतु अस्य कर्तरि प्रयोगं करोतु अस्तु च अस्य कर्तरि प्रयोगः मणि मध्ये अस्ति खलु सर्वकारेण सर्वकारः सर्वकारः अत्र द्वितीय विभक्तौ करोतु नागरिकाः किं भवति नागरिकान् सर्वकारः नागरिकान् परमुख प्रेक्षिणः न विधिलिंग मध्ये किं भवति न कारयेत् न कुर्यात् सर्वकारः नागरिकान् परमुख प्रेक्षिणः न कुर्यात् अवगच्छति वा अत्र परमुख प्रेक्षिणः अत्र नकारान्त स्त्री पुल्लिंग शब्द अस्ति अतः प्रेक्षिणः इति अस्ति अग्रे कस्य क्रमः अस्ति एतत् शब्दस्य क्षम्यताम् अस्य शब्दस्य विवरणं दास्यामि वा परमुख प्रेक्षिणः सर्वे अवगच्छति वा महोदय षष्ठी विभक्ति महोदय षष्ठी नास्ति अतः अहम् अत्र विवरणं दातुम् इच्छामि प्लस ईक्षते इति प्रातिपदिकम् अस्ति प्रथमा विभक्तौ एकवचने योगिनः योगिना योगिभ्यां योगिभिः इति भवति सर्वत्र अनन्तरं षष्ठी एकवचनं किं भवति योगिनः योगिनोः योगिनाम् अधुना अत्र पक्षिन् इति शब्दः अस्ति तर्हि अत्र किं भवति पक्षिणी पक्षिणौ पक्षिणः पक्षिणौ पक्षिणः पक्षिणः
तत्रापि नकारः भविष्यति। नकारः भवति, अत्र शकारः अस्ति, मूर्धन्यशकारः अस्ति, अतः नकारस्य नकारः। पक्षी पक्षिणौ पक्षिणः, नौ अपि नकारः एव। क्षम्यताम्, अत्र नौ इति, क्षम्यताम्। So this pakshi is not the bird, this pakshi is to look, pakshi. So atra ekanimisha kutra gacchati. Atra Isn't it prakshi or prekshi? Kshamatam, I made a mistake again. I'm sorry. Atra it's a prekshin. So there it will be prekshin, not prakshin. Kshamatam, I made a mistake. क्षम्यताम्, अत्र प्रेक्षी इति भवति। प्रेक्षिणः, प्रेक्षिणः, तर्हि अत्र किम् अस्ति? प्रेक्षिणः, नागरिकाः, प्रेक्षिणः। अत्र मधुमती का महोदय आसीत्? मधुमती खलु? मधुमती महोदय, अस्मिन् वाक्ये परमुख प्रेक्षिणः कस्मिन् विभक्तौ अस्ति? कस्यां विभक्तौ अस्ति? प्रेक्षिणः कस्यां विभक्तौ अस्ति? द्वितीय। अत्र पश्यतु, प्रथम। वाक्यः कर्मणि प्रयोगः अस्ति खलु वाक्यं? तर्हि कस्मिन् कस्यां विभक्तौ अस्ति? प्रथमा बहुवचनं। प्रथमा बहुवचनं। सर्वकारः नागरिकान् परमुख प्रेक्षिणः न कुर्यात्। अत्र परमुख प्रेक्षिणः कस्यां विभक्तौ अस्ति? द्वितीय अस्ति। द्वितीया बहुवचने अस्ति। उत्तमम्। अस्तु, तर्हि सर्वे अवगच्छन्ति इति मत्वा अग्रे गच्छामः। कस्य क्रमः अस्ति अग्रे? मधुमती महोदय, स्वप्ना एव वा? उत्तमम्। समयः जातः वा? दीर्घः लेखः अस्ति अत्र वस्तुतः। अस्तु, तर्हि अधुना एकनिमिष एव अधिकम् अहं स्वीकरोमि। नूतनाः शब्दाः वदन्तु। ये अद्य पठितवन्तः सर्वे नूतनान् शब्दान् वदन्तु। अनिल महोदय, Can you open that? Utkata something. Utkata. अस्तु, पश्यन्तु। परमुख प्रेक्षिणः महोदय। परमुख प्रेक्षिणः। अत्र अनन्तरं राष्ट्रीय प्रतिशीर्षम् आयः। राष्ट्रीय प्रतिशीर्षम् अपि आयः। अनन्तरं समग्रः आन्तरिक उत्पादः काङ्क्षिणः। काङ्क्षिणः। डिजायर। डिजायर। विधीयन्ते, विधीयते, विधीयन्ते। अनन्तरं प्रतिपदं नूतनपदं। किं? प्रतिपदं प्रतिपदं नास्ति। Every word is new to me. That's what I wanted to say. 10:40. So. निरुच्यते, प्रवर्तमानं, दीयमानं तु सर्वम् अस्ति। अधिकं शाणच् प्रयोगमस्ति, अतः शाणच् प्रयोगमस्ति, कुत्रचित् शाणच् प्रयोगमस्ति। परञ्च नूतनाः शब्दाः किं सम्मुखीकुर्वन्ति? प्रथममेव आकुलयन्ति, आकुलयन्ति। तर्हि सर्वाः किं वदामः, सर्वान् नूतनान् शब्दान् लिखन्तु सर्वे। नाम एतत् एषः लेखः अहं गणे प्रेषयिष्यामि। अस्तु, समापयामः। मन्त्रेण समापयामः।
सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम शांति शांति शांति। श्री गुरुभ्यो नमः। हरि ओम। हरि ओम। धन्यवादः सर्वेभ्यः। शुभरात्रिः, शुभदिनं। धन्यवादः महोदय। अग्रिमवारं करिष्यामि। अग्रिमवारं पूर्णं करिष्यामि। न इन्द्रा महोदयाय कक्षायाः अग्रे कदा भविष्यति कक्षा? बहु सम्यक् भविष्यति महोदय। कदा भविष्यति अधुना? कदा भविष्यति? गत 12 दिनानि। ओ एवं वा? कदा भविष्यति अधुना? कदा भविष्यति? When will it happen again? तदहं न जानामि। इन्दिरा महोदय भवती स्पष्टीकरणं ददातु। इदानीं न चिन्तितवती महोदय। ह्यः एव शिबिरस्य समापनदिनम् आसीत्। ओ एवं वा? ओहो। तर्हि तस्य चलचित्रम् अस्ति वा भवत्याः समीपे? न महोदय, रेकार्डिङ्ग् नास्ति वा? तत्र न। तर्हि अग्रिमवारम् अस्मान् सूचयन्तु कृपया। यदा भविष्यति तदा अस्मान् सूचयन्तु। अहं निश्चयेन आगमिष्यामि। अहमपि गतवती। किं कार्तिक महोदय किं भवति? मम आत्मविश्वासः उत्कर्षं भवेत्। उत्तमम् उत्तमम्। बहु शब्दाः ज्ञातवान्। ओ नूतनाः शब्दाः वा? नूतनशब्दाः ज्ञातवान्, बहु विषयान् ज्ञातवान्। तर्हि सम्भाषण शिबिरम् अस्ति वा अन्यत् किमपि अस्ति? सम्भाषण शिबिरमेव। सम्भाषण शिबिरम्। उत्तमम्। महोदय अहमपि गतवती। ओ भवती अपि गतवती वा? अहमपि इन्द्रा महोदयस्य वर्गे एकदिनं गतवती। एवं वा? तर्हि महोदय भवती What are you all talking about? संस्कृत भारती प्रारूपमेव करोति वा इन्दिरा महोदय? महोदय संस्कृतभारत्याः ऑनलाइन शिबिरम् अस्ति। ऑनलाइन शिबिरं। सम्भाषणवर्गः। सम्भाषणवर्गः। एवं वा? अस्तु। तर्हि अग्रिमवारं कृपया सूचयतु महोदय। अग्रिमे वर्गे भवान् तस्य विवरणं किञ्चित् ददातु। अद्य अभ्यासवर्गः आरम्भम् अद्य भविष्यति। आरम्भं भविष्यति। अनुवर्तन वर्गः वा? अभ्यास अनुवर्तन। भवती स्वीकरोति वा? न महोदय, अभ्यासवर्गः अन्य शिक्षिका चालयति। सुकन्या महोदय उक्तवती, सा उक्तवती इदं गच्छतु, इदं बहु उत्तमं भविष्यति इति। मामपि सूचयतु, अहमपि आगमिष्यामि। आं महोदय, बहु उत्तमं चालयति। अस्तु अस्तु, अहमपि तत्र पठितुम् इच्छामि कथं चालयति। महोदय केवलं सम्भाषणवर्गस्य भाषा एव अहं जानामि। चिन्ता नास्ति। न जानामि महोदय। चिन्ता नास्ति, यथाशक्यं चिन्ता। अस्तु। आत्मविश्वासतया भाषणं वृद्धिं भविष्यति। आत्मविश्वासेन वदति वा? आत्मविश्वासेन। उत्तमम् उत्तमम्। तेन छात्राणाम् आत्मविश्वासस्य वर्धनमपि भवति खलु? चिन्तयन्ति नाम वयमपि वक्तुं शक्नुमः, एतादृशं वयमपि शक्नुमः, धाराप्रवाहिकरूपेण वयमपि वक्तुं शक्नुमः। गंगा प्रवाहेन न इन्द्र महोदय, गंगा प्रवाहेन प्रवाहेन सरलं भाषणं कुर्मः। ओ गंगा प्रवाहेन। तेषाम् वर्धनस्य कृते वयं शिक्षकः सदा वदति, गंगा प्रवाह एव भवन्तः मुखतः संस्कृतवाक्यानि
आगच्छन्ति अधुना अधुना स्वच्छेन गङ्गाप्रवाहेण संस्कृतं वदन्तु। सा भाषा स्वच्छ गंगा प्रवाहिततः वाक्यानि आगतानि। उत्तमम् उत्तमम् उत्तमम्। यः समाप्तवर्गे छात्राः बहु कथा भाषणं ड्रामा इति कृतवन्तः। प्रतिभा प्रदर्शनमस्ति खलु? बहु उत्तमम् उत्तमम्। इन्दिरा महोदय धन्यवादः। सुकन्या महोदय धन्यवादः। इन्दिरा महोदय कृपया सूचयतु। कृपया वाट्साप् मध्ये सूचयतु भगिनी। आं भगिनि। अस्तु, धन्यवादः सर्वेभ्यः पुनः एकवारं। धन्यवादः। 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 धन्यवादः।